नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। केंद्रीय मंत्री नितिन गडकरी मंचे भाषणं कुर्वन् अकस्मात् मूर्छितः अभवत्। नितिन गडकरी भाषणं कर्तुं मञ्चस्य उपरि आगतः। किञ्चित् कालं यावत् उक्त्वा सः सहसा मूर्छितः अभवत्। सः मञ्चे उपस्थितैः श्रमिकैः गृहीतः। पश्चात् तत्र वैद्यः आहूतः। गडकरी इत्यस्य चिकित्सा बहुसमयपर्यन्तं प्रचलति स्म। नागपुरतः नितिन गडकरी नाम निर्देशितः अस्ति। ततः एकनाथ शिंदे शिवसेना प्रत्याशी राजश्री पाटिलम् इत्यस्याः प्रचारार्थं युवतमालम् अगच्छत्। पाकिस्तानस्य मैत्रीदेशाः भारतस्य उपरि क्रुधाः सन्ति। भारतस्य आर्मेनिया देशस्य च सम्बन्धाः निरन्तरं सुदृढाः भवन्ति। भारतम् आर्मेनिया देशाय शस्त्राणि आपूर्तिं करोति, येन फ्रांस ग्रीस देशाभ्यां सह आर्मेनिया देशस्य मुख्यशत्रवः अजर्बैजान देशाः क्रुधाः भवन्ति। अजर्बैजान देशः पाकिस्तानस्य सुहृदः अस्ति, यः काश्मीर विषये पाकिस्तानेन सह तिष्ठति। आर्मेनिया देशः तु काश्मीर विषये भारतेन सह तिष्ठति। केन्द्रीय गृहमन्त्री अमित शाह अद्य ओडिशानगरम् आगच्छति। केन्द्रीय गृहमन्त्री अमित शाह अद्य ओडिशानगरं प्रति आगच्छति। सन्पुरे जनसभां सम्बोधयिष्यति। अमित शाहस्य ओडिशानगरस्य भ्रमणस्य पूर्णविवरणं पूर्वमेव आगतम् अस्ति। अमित शाह अप्रिल मासस्य 25 दिनाङ्के सायं पादन्न 4 झारसुगुडा नगरस्य वीरसुरेन्द्र साई विमानस्थानकं प्राप्स्यति। ततः अपराह्ने 10:04 विशेषेण वायुयानेन सन्पुरं गमिष्यति। छायाचित्रं गृहीतसमये एका महिला अग्नौ पतिता। इंडोनेशिया देशे चीन देशस्य एकस्याः महिलायाः कष्टप्रदा दुर्घटना अभवत्। चीन देशस्य एका महिला अग्नौ पतित्वा मृता। छायाचित्रं गृह्णन्ती सा महिला ज्वालायां पतिता। अस्याः स्त्रियायाः वयः 31 वर्षाणि इति कथ्यते। न्यूयॉर्क पोस्ट पत्रिकायाः अनुसारं हुआंग लियोंग इति महिला भर्त्रा सह भ्रमणार्थम् आगता आसीत्। प्रारम्भिक विद्यालय अवकाशेषु छात्राणां कृते मध्याह्नभोजन व्ययः। राज्यस्य सर्वे विद्यालयाः एप्रिल मासस्य 15 दिनाङ्कात् अवकाशः भविष्यन्ति। राज्ये वर्धमानम् उत्तापं दृष्ट्वा एतादृशी व्यवस्था कृता अस्ति। राज्य सर्वकारेण 25 एप्रिलतः 12 श्रेणीपर्यन्तं विद्यालयेषु ग्रीष्मकालीन अवकाशस्य घोषणा कृता अस्ति। अस्मिन् समये मध्याह्नभोजनस्य व्ययेन सह विद्यालयस्य बालकानां कृते तण्डुलप्रदानं भविष्यति। NMPM पोषण राज्य नोडल अधिकारी रघुराम आर अय्यरस्य पक्षतः सर्वजिल्ला दण्डाधिकारिन् पत्रं प्रेषितः। अमेरिका देशे मोदी सदृशस्य नेतुः आवश्यकता वर्तते। प्रधानमन्त्री नरेन्द्र मोदी इत्यस्य लोकप्रियता सम्पूर्णे विश्वे द्रष्टुं शक्यते। अधुना जनाः वदन्ति यत् अमेरिका देशाय तस्य सदृशस्य नेतुः आवश्यकता अस्ति। विश्वस्य प्रसिद्धः उद्योगः JP मोर्गान चेज एवं उद्योग इत्यस्य मुख्याधिकारी जमी डिमन इत्यनेन भारतस्य प्रधानमन्त्री नरेन्द्र मोदी इत्यस्य प्रशंसा कृता अस्ति। गाजा देशे इस्राएल सेनायाः क्रूरता 200 शवाः बहिः आगताः। इस्राएल हमास देशयोः युद्धं गमनात् 200 दिनानि व्यतीतानि। गाजा नगरे इस्राएल सेनायाः नरसंहारस्य विषये अमेरिका देशः अपि क्रुधः अस्ति। अमेरिका देशेन इस्राएलस्य एकस्य सैन्यदलस्य विरुद्धं प्रतिबन्धः घोषितः। इदानीं गाजा नगरे IDF संघस्य नूतनः आक्रमणः प्रकाशितः अस्ति। हमास संचालकानां मते खान यूनिस चिकित्सालयस्य द्वारम् उद्घाटनेन 200 जनानां शवाः बहिरागताः। भारतस्य स्वदेशी क्षेपणास्त्र शक्तिः वर्धमाना अस्ति। भारतं सैन्यक्षमतां निरन्तरं सुदृढां करोति तथा नूतनानां क्षेपणास्त्राणां परीक्षणम् अपि करोति। भारतीय वायुसेना इदानीं मेक इन इंडिया माध्यमेन बृहत् संख्यायाम् इस्राएल क्षेपणास्त्राणां निर्माणस्य योजनां कुर्वन् अस्ति, यतः एतत् अद्वितीयं क्षमताम् अयच्छति। भारतं निरन्तरं स्वस्य क्षेपणास्त्रशक्तिं वर्धयति। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।